प्रिय मित्रों नमस्कार। आज नागपंचमी है। नागपंचमी के दिन नाग स्तोत्र एवं सर्प सूक्त स्तोत्र का पाठ श्रवण करना चाहिए। पितृदोष शांति एवं काल सर्प दोष शांति के लिए आप पाठ श्रवण करें। आइए पाठ शुरू करते हैं। श्रीनाग स्तोत्रम अगस्त्यश्च पुलस्त्यश्च वैशंपायन एव च सुमन्तु जैमिनिश्चैव पंचैते वज्रवारकाः मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डल अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः यत्राहि साई भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा अनन्तं वासुकीशेष पद्मनाभं च कम्बलं शङ्खपालधार्तराष्ट्र तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां सायंकाले पठेन्नित्यं प्रातःकाले विशेषतः तस्मै विषभयं नास्ति सर्वत्र विजयीं भवेत्। नागगायत्री मंत्रम्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो सर्पः प्रचोदयात्। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामो वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। श्रीनागस्तोत्रम् अगस्त्यश्च पुलस्त्यश्च वैशंपायन एव च सुमन्तु जैमिनिश्चैव पंचैते वज्रवारकाः मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डल अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः यत्राहि साई भगवान् यत्रास्ते हरिरीश्वरः
भंगो भवति वज्रस्य तत्र शूलस्य का कथा। अनन्तं वासुकीशेष पद्मनाभं च कम्बलं शङ्खपालधार्तराष्ट्र तक्षकं कालियं तथा। एतानि नवनामानि नागानां च महात्मनां सायंकाले पठेन्नित्यं प्रातःकाले विशेषतः। तस्मै विषभयं नास्ति सर्वत्र विजयीं भवेत्। नागगायत्री मंत्रम्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो सर्पः प्रचोदयात्। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतयेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामो वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। श्रीनागस्तोत्रम्। अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः। मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डल। अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः। यत्राहि साई भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा। अनन्तं वासुकीशेष पद्मनाभं च कम्बलं शङ्खपालधार्तराष्ट्र तक्षकं कालियं तथा। एतानि नवनामानि नागानां च महात्मनां सायंकाले पठेन्नित्यं प्रातःकाले विशेषतः। तस्मै विषभयं नास्ति सर्वत्र विजयीं भवेत्। नागगायत्री मंत्रम्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो सर्पः प्रचोदयात्। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः
वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतयेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामो वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। श्रीनागस्तोत्रम् अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डल। अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः। यत्राहि साई भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा। अनन्तं वासुकीशेष पद्मनाभं च कम्बलं शङ्खपालधार्तराष्ट्र तक्षकं कालियं तथा। एतानि नवनामानि नागानां च महात्मनां सायंकाले पठेन्नित्यं प्रातःकाले विशेषतः तस्मै विषभयं नास्ति सर्वत्र विजयीं भवेत्। नागगायत्री मन्त्रम् ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो सर्पः प्रचोदयात्। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः
प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामो वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। श्रीनागस्तोत्रम् अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डल। अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः। यत्राहि साई भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा। अनन्तं वासुकीशेष पद्मनाभं च कम्बलं शङ्खपालधार्तराष्ट्र तक्षकं कालियं तथा। एतानि नवनामानि नागानां च महात्मनां सायंकाले पठेन्नित्यं प्रातःकाले विशेषतः। तस्मै विषभयं नास्ति सर्वत्र विजयीं भवेत्। नागगायत्री मन्त्रम् ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो सर्पः प्रचोदयात्। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामो वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। श्रीनागस्तोत्रम् अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः
मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डल अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः यत्राहि साई भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा अनन्तं वासुकीशेष पद्मनाभं च कम्बलं शङ्खपालधार्तराष्ट्र तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां सायंकाले पठेन्नित्यं प्रातःकाले विशेषतः तस्मै विषभयं नास्ति सर्वत्र विजयीं भवेत्। नागगायत्री मन्त्रम् ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो सर्पः प्रचोदयात्। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामो वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। श्रीनागस्तोत्रम् अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डल अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः यत्राहि साई भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा अनन्तं वासुकीशेष पद्मनाभं च कम्बलं शङ्खपालधार्तराष्ट्र तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां सायंकाले पठेन्नित्यं प्रातःकाले विशेषतः तस्मै विषभयं नास्ति
सर्वत्र विजयीं भवेत्। नागगायत्री मन्त्रम्। ॐ नवकुलाय विद्महे विसदन्ताय धीमहि तन्नो सर्पः प्रचोदयात्। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतयेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामो वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। श्रीनागस्तोत्रम्। अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डल। अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः। यत्राहि साई भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा। अनन्तं वासुकीशेष पद्मनाभं च कम्बलं शङ्खपालधार्तराष्ट्र तक्षकं कालियं तथा। एतानि नवनामानि नागानां च महात्मनां सायंकाले पठेन्नित्यं प्रातःकाले विशेषतः। तस्मै विषभयं नास्ति सर्वत्र विजयीं भवेत्। नागगायत्री मन्त्रम्। ॐ नवकुलाय विद्महे विसदन्ताय धीमहि तन्नो सर्पः प्रचोदयात्। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा।
सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतयेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामो वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। श्रीनागस्तोत्रम् अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डल। अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः। यत्राहि साई भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा। अनन्तं वासुकीशेष पद्मनाभं च कम्बलं शङ्खपालधार्तराष्ट्र तक्षकं कालियं तथा। एतानि नवनामानि नागानां च महात्मनां सायंकाले पठेन्नित्यं प्रातःकाले विशेषतः। तस्मै विषभयं नास्ति सर्वत्र विजयीं भवेत्। नागगायत्री मन्त्रम् ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो सर्पः प्रचोदयात्। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतयेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामो वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः
नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। श्रीनागस्तोत्रम् अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डल। अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः। यत्राहि साई भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा। अनन्तं वासुकीशेष पद्मनाभं च कम्बलं शङ्खपालधार्तराष्ट्र तक्षकं कालियं तथा। एतानि नवनामानि नागानां च महात्मनां सायंकाले पठेन्नित्यं प्रातःकाले विशेषतः। तस्मै विषभयं नास्ति सर्वत्र विजयीं भवेत्। नागगायत्री मन्त्रम् ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो सर्पः प्रचोदयात्। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामो वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। श्रीनागस्तोत्रम् अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डल। अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः। यत्राहि साई भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य
तत्र शूलस्य का कथा। अनन्तं वासुकीशेष पद्मनाभं च कम्बलं शङ्खपालधार्तराष्ट्र तक्षकं कालियं तथा। एतानि नवनामानि नागानां च महात्मनां सायंकाले पठेन्नित्यं प्रातःकाले विशेषतः। तस्मै विषभयं नास्ति सर्वत्र विजयीं भवेत्। नागगायत्री मन्त्रम्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो सर्पः प्रचोदयात्। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतयेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामो वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। इसी प्रकार के वीडियो देखने के लिए हमारे चैनल को ज़्यादा से ज़्यादा सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। मिलते हैं अगले वीडियो में। हर हर महादेव।